दीनबन्धु अष्टकम् यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमं ते दृग्गोचरो भवतु मेद्य स दीनबन्धुः चक्रं सहस्रकरचारुकरारविन्दे उर्वीगदादरवरश्च विभाति यस्या पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भगवतु मेत्य स दीनबन्धुः येनोद्रुता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूस्थगितानुकूलैः सम्मोचितो जलचरस्य मुखात् गजेन्द्रो दृग्गोचरो भवतु मेत्य स दीनबन्धुः यस्यार्द्रदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन धनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोर्कयमानिलाद्य दृग्गोचरो भवतु मेत्य स दीनबन्धुः गायन्ति सामकुशलायमजम्मकेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषापुरुषं शरीरे दृग्गोचरो भवतु मेत्य स दीनबन्धुः आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पननिमित्तगृहीतमूर्तिः यत्सर्वगोपीकृतशेषशरीरशय्यो दृग्गोचरो भवतु मेत्य स दीनबन्धुः यस्याङ्घ्रिपङ्कजमणीन्द्रमुनीन्द्रबृन्दैराराध्यते भवदवानलदाः सन्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेत्य स दीनबन्धुः यन्नामकीर्तनपरस्वपचोऽपि मानं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममागमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेद्य स दीनबन्धुः दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितम् यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति इति श्रीपरमहंसस्वामी ब्रह्मानन्दविरचितं दीनबन्ध्वष्टकं सम्पूर्णम्।